श्रीमद्भागवत महापुराणं पंचमस्कंदः अथ षष्ठोऽध्यायः। ஐந்தாவது ஸ்கந்தம் ஆறாவது அத்தியாயம். ரிஷபதேவர் உடலை நீத்தல். ராஜோவாச்ச நனூனம் பகவன் ஆத்மா ராமானாம் யோகசமேரித ஞானாவபர்ஜித கர்மபீஜானாம் ஐஸ்வர்யாணி புனః क्लेशदानि भवितुमर्हन्ति यदृच्छयोपगतानि। ऋषिरुवाच सत्यमुक्तं किन्पिह वा एकेन मनसो अद्धा विश्रम्भम् अनवनस्थानस्य षठकिरात इव संगच्छन्ते तथा चोक्तं न कुर्यात् कर्हिचित् सख्यं मनसि ह्यनवस्थिते यद्विश्रम्भात् शिराच्छीर्णं सस्कन्द तप ऐश्वरम् नित्यं ददाति कामस्य चित्रं तमनुयेरयः योगिनः कृतमैत्रस्य पत्युर्जायेव पुंशली कामो मन्युर्मदालोभः शोकमोहाभयादयः कर्मबन्धश्च यन्मूलः स्वीकुर्यात् कः नु तद्बुधः। अथैवम् अखिललोकपालललामोऽपि विलक्षणैर्जडवद् अवधूतवेषभाषा चरितैरवलक्षित भगवत्प्रभावः योगीनां साम्बराय विधिम् अनुशिक्षयन् स्वकलेवरं जिहासुरात्मन्यात्मानम् असंव्यवहितम् अनर्थान्तरभावेन अन्वीक्ष्यमान उपरतानुवृत्तिः उपरराम तस्य हवा एवं मुक्तलिङ्गस्य भगवत ऋषभस्य योगमायावासनया देह इमां जगतीम् अभिमानाभासेन संक्रममानः कोङ्गवेङ्गकुटकान् दक्षिणकर्णाटकान् देशान् यदृच्छयोपगतः कुटकाचलो पवन आस्य कृताश्मकवल उन्माद इव मुक्तमूर्धजः असंवीत एव विचचार। अथ समीरवेगविधूतवेणुविकर्षणजातोक्रधावानलस्तद्वदनमालेलिहानः सह तेन दधाः यस्य किलानुचरितमुपाकर्ण्य कोङ्कवेङ्ककुटकानां राजार्हन्नामोपशिक्ष्य कलौ अधर्म उत्कृष्यमाने भवितव्येन विमोहितः स्वधर्मपथम् अकुतो भयम् अपहाय कुपतपाकण्ठमसमञ्जसं निजमनीषया मन्दः सम्प्रवर्तयिष्यते येन वावकलौ मनुजापसदा देवमायामोहिताः स्वविधिनियोग शौचचारित्रविहीनाः देवहेलनानि अपवृत्तानि निजनिजेच्छया गृह्णाना अस्नान् अनाचमनौ अशौच केशोल्लुञ्चनादीनि कलिना धर्म बहुलेन उपहत धियो ब्रह्म ब्राह्मण यज्ञ पुरुषलोकविदूषकाः प्रायेण भविष्यन्ति ते च ह्यर्वाक्तनया निजलोकयात्रया
अन्तःपरम्परया आश्वस्ताः तमस्यन्दे स्वयमेव प्रपतिष्यन्ति। अयम् अवतारो रजसोपप्लुतकैवल्योपशिक्षणार्थः। तस्यानुगुणान् श्लोकान् गायन्ति अहो भुवः सप्त समुद्रवद्या। वीपेषु वर्षेषु अवधि पुण्यमेतत् गायन्ति यत्रत्य जना मुरारेः कर्माणि भद्राणि अवतारवन्ति। अहो नुवंशो यशसावधातः प्रयव्रतो यत्र पुमान् पुराणः। कृतावतारः पुरुषः स आद्यः सचारधर्मं यदहर्महेतुं। कोऽन्वस्य काष्ठाम् अपरमनुगच्छेत् मनोरथेन अपि अभवस्य योगी यो योगमाया स्पृहयत्युदस्ताः ह्यसत्तया येन कृतप्रयत्नाः। इति स्म सकलवेदलोकदेवब्राह्मणगवां परमगुरोर्भगवत ऋषभाख्यस्य विशुद्धाचरितमीरितं पुंसां समस्तदुश्चरिताभिहरणं परममहामङ्गलायनम्। इदमनुश्रद्धया उपचितयानु शृणोत्या श्रावयति वावहितो भगवति तस्मिन् वासुदेव एकान्ततो भक्तिः अनयोरपि समनुवर्तते। यस्यामेव कवयः आत्मानम् अविरतं विविधवृजिनसंसारपरितापोपतप्यमानम् अनुसवनं स्नापयन्तस्तयैव परया निर्वृत्या ह्यपवर्गम् आत्यन्तिकं परमपुरुषार्थमपि स्वयमासादितं। नो एवाद्रियन्ते भगवति यत्त्वेनैव परिसमाप्तसर्वार्थाः। राजन्पतिर्गुरुरलं भवतां यदूनां दैवं प्रियकुलपति क्व च किङ्करो वः। अस्त्वेवमङ्ग भगवान् भजतां मुकुन्दो मुक्तिं ददाति कर्हिचित्स्मन भक्तियोगम्। नित्यानुभूतनिजलाभ निवृत्ततृष्णः श्रेयस्यतत्र च नया चिरसुप्तबुद्धेः लोकस्य यः करुणया अभयमात्मलोकम् आख्यान्नमो भगवते वृषभाय तस्मै। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे ऋषभदेवानुचरिते नाम षष्ठोऽध्यायः। हरे नमः हरे नमः हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।